ओ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः हरिः ॐ तत्सत् Guru Hari Om everyone and welcome to another session of Gita Yoga. Today we are beginning the learning to chant Karma Yoga chapter number 3. Let us begin. Let us learn the first three shlokas including the, the opening shloka. ओम ओम श्री श्री परमात्मने परमात्मने नमः नमः अथ अथ तृतीय तृतीय अध्यायह अध्यायह कर्म कर्म योगह योगह ॐ श्रीपरमात्मने नमः ॐ श्रीपरमात्मने नमः अथ तृतीयोऽध्यायः अथ तृतीयोऽध्यायः कर्मयोगः कर्मयोगः ॐ श्री परमात्मने नमः अथ तृतीयोऽध्यायः कर्मयोगः ॐ श्री परमात्मने नमः अथ तृतीयोऽध्यायः कर्मयोगः सेल्युटेशन् टु द मोस्टस्पीशियस् डिवैन् आल् हेन्स् फोर्त् ಥರ್ಡ್ ಚಾಪ್ಟರ್ ಕರ್ಮಯೋಗ ಎಲ್ಲರಲ್ಲಿಯೂ ಇರುವ ಅತ್ಯಂತ ಮಂಗಳಕರವಾದ ಪರಮಾತ್ಮನಿಗೆ ನಮಸ್ಕಾರಗಳು ಇನ್ನು ಮುಂದೆ ಕರ್ಮಯೋಗ ಎಂಬ ಮೂರನೇ ಅಧ್ಯಾಯ ಅರ್ಜುನ ಅರ್ಜುನ उवाच उवाच जययसि जययसि चेत चेत कर्मणः कर्मणः ते, ते ते मता मता बुद्धिः बुद्धिः जनार्दन जनार्दन तत् तत् तत, किम् किम् कर्मणि कर्मणि घोरे घोरे माम माम घोरेजयसी निजयसी केशव केशव अर्जुन उवाच अर्जुन उवाचेस्ते ज्यायसी कर्मणस्ते ಮು್ದಿರ್ಜನಾ ಮತ ಬುಧಿರ್ಜನಾ ತತ್ಕಿ ಕಮಣಿ ಘೋರೆ ಮಾಂ ತತ್ ಕಣಿ ಘೋರೆ ಮಾಂ ನಿಜಯಿ ಕೇಶವ ನಿಜಿ ಕೇಶವ ಅರ್ಜುನ ಉಚ अर्जुन उवाच ज्यायसि चेत्कर्मणस्ते मता बुद्धिर्जनार्दन ज्यायसि चेत्कर्मणस्ते मता बुद्धिर्जनार्दन तत् किं कर्मणि घोरे माम् नियोजयसि केशव कर्मणि घोरे मां नियोजयसि केशव अर्जुन उवाच ज्यायसि कर्मणस्ते मता बुद्धिर्जनार्दन तत् किं कर्मणि घोरे माम् नियोजयसि केशव अर्जुन उवाच ज्यायसी चेत कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे माम नियोजयसी केशव Arjuna said, ओ Janardana, if you consider knowledge superior to action, ದೆನ್ ವೈ ಡಿಯು ಆಸ್ಕ್ ಅರ್ಜುನನು ಹೇಳಿದ ಓ ಜನಾರ್ದನೇ ನೀನು ಜ್ಞಾನವನ್ನು ಕ್ರಿಯೆಗಿಂತ ಶ್ರೇಷ್ಠವೆಂದು ಪರಿಗಣಿಸಿದರೆ ಈ ಭಯಂಕರ ಯುದ್ಧವನ್ನು ಮಾಡಲು ನನ್ನನ್ನು ಏಕೆ ಕೇಳುತ್ತಿ व्यामिश्रेण व्यामिश्रेण इव इव वाक्येन वाक्येन बुद्धिं बुद्धिं मोहयसि मोहयसि इव इव मे मे तत् तत् एकम् एकं वद वद निश्चित्य निश्चित्य

बुद्धिम् मोहयसीव मे तदेकं वद निश्चित्य तदेकं वद निश्चित्य येन श्रेयोहमाप्नुयाम् येन व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोहमाप्नुयाम् तदेकं वद निश्चित्य ेयोऽहमाप्नुयाम् व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोहमाप्नुयाम् व्यामिश्रेणेव वाक्येन బుద్ధిక్ ನನ್ನ ಬುದ್ಧಿಯು ವಿಚಲಿತವಾಗಿದೆ ನಾನು ಅತ್ಯುನ್ನತ ಒಳಿತನ್ನು ಸಾಧಿಸುವ ಏಕೈಕ ಮಾರ್ಗವನ್ನು ದಯವಿಟ್ಟು ನನಗೆ ನಿರ್ಣಾಯಕವಾಗಿ ತಿಳಿಸು ಅಸತೋ ಮಾ सद्गमय तमसोमा ज्योतिर्गमय मृत्योर्मा अमृतं गमय ॐ शान्तिशान्ते शान्तिः मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु हरिः ओं तत्सत् श्रीगुरुभ्यो नमः Sarvam Shri Krishna Hari Hariyam, everyone. Thank you for joining today.